मार्कण्डेय उवाच नारायणं परं ब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम सहस्रशीर्षः पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमः पायात् देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। इति श्री वेङ्कटेश्वर वज्रकवचं सम्पूर्णम्।